श्री शिवाष्टोत्तर शतनामस्तोत्रम्। पार्वत्युवाच शरीराधर्महं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचस्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री सदाशिव परमात्मा देवता गौरी उमा शक्तिः श्री शाम सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। धवलपुष्पमिन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशम् हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्तयामि। ॐ शिवो महेश्वरः शम्भु पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी-नीललोहितः शशङ्खः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तस्य मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्नानो रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः
शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषा दन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संमितम् शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादम् त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाचूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतम् शतरुद्रत्रिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः स्वकृत्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपतेरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते शरीराधर्महं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचस्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतम् शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री सदाशिव परमात्मा देवता गौरी उमा शक्तिः श्री साम सदाशिव प्रीत्यर्थे जपे विनियोगः अथ ध्यानम् शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यम् वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम् धवलपुष्पमिन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशम् हरिणपरशुपाणिं चारुचन्द्रार्धमौलिम् हृदयकमलमध्ये सन्ततं चिन्तयामि ॐ शिवो महेश्वरः शम्भु पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दीनीललोहितः शशङ्खः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभ शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपाली कामारी रन्धकासुरसूदनः
गंगाधरो ललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तस्य मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्नानो रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषा दन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संमितं शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादम् त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाचूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्या न संशयः स्वकृत्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपतेरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते शरीराधर्महं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचस्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री सदाशिव परमात्मा देवता गौरी उमा शक्तिः श्री साम सदाशिव प्रीत्यर्थे जपे विनियोगः अथ ध्यानम् शान्ताकारं शिखरिशयनं
नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम् धवलपुष्पमिन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशम् हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्तयामि। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दीनीललोहितः शशङ्खः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्नानो रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषा दन्तभिदव्यग्रो दक्षाध्वरहरोहरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संमितं शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादम् त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाचूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्य
मेकावृत्या न संशयः स्वकृद्वानामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते शरीराधर्महं शम्भुर्येन प्राप्स्यामि केशव तदिदानीं समाचस्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री सदाशिव परमात्मा देवता गौरी उमा शक्तिः श्री साम सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम् शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यम् वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम् धवलपुष्पमिन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशम् हरिणपरशुपाणिं चारुचन्द्रार्धमौलिम् हृदयकमलमध्ये सन्ततं चिन्तयामि। ॐ शिवो महेश्वरः शम्भु पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दीनीललोहितः शशङ्खः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभ शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तस्य मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रह सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्
भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्नानो रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संमितम् शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादम् त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाचूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतम् शतरुद्रत्रिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः स्वकृत्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपतेरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते शरीराधर्महं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचस्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतम् शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् ॐ अस्य श्री शिवाष्टोत्तरशतदिव्यनामस्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री सदाशिव परमात्मा देवता गौरी उमा शक्तिः श्री साम सदाशिव प्रीत्यर्थे जपे विनियोगः अथ ध्यानम् शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यम् वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम् धवलपुष्पमिन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशम् हरिणपरशुपाणिं चारुचन्द्रार्धमौलिम् हृदयकमलमध्ये सन्ततं चिन्तयामि ॐ शिवो महेश्वरः शम्भु पिनाकी शशिशेखरः वामदेवो विरूपाक्ष कपर्दी नीललोहितः
सशङ्खः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रकपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कीर्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिः स्नानो रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संमितं शङ्करस्य प्रिया गौरी जपत्वा शम्भुप्रसादम् त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाचूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्या न संशयः स्वकृत्वा नामभिः पूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपतेरेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। श्रीशिवरहस्ये गौरीनारायणसंवादे श्रीशिवाष्टोत्तरशतदिव्यनामामृतस्तोत्रम् श्रीशिवार्पणमस्तु। ॐ नमः शिवाय।